अम्मे नारायणा देवी नारायणा लक्ष्मी नारायणा भद्रे नारायणा त्वदिच्छया देवी पुलस्त्य वाचा पराशराद् विष्णु पुराण कर्तुः मुनेर्हरिर्लोकहिताय दीपात् यथा प्रदीपो जनि कृष्णनामा वेदं चतुर्धा विदधत् स कृष्णद्वैपायनो व्यास इति प्रसिद्धः वेदान्तसूत्राणि पुराणजालं महेतिहासं च महांश्चकार तपप्रवृत्तकलविङ्कपोतं मात्रा स संलालितमाश्रमान्ते पश्यन्नधन्यामनपत्यतां स्वां सपुत्रभाग्यातिशयं च दध्यौ सत्पुत्रलाभाय तपश्चिकीर्षुः तीव्रं महामेरुसमीपमेत्यम् आराधनीयक इति क्षणं स चिन्तातुरो लोकगुरुस्थितोऽभूत् श्रीनारदस्तत्र समागतस्त्वत् कृपाकटाक्षाङ्गुरवन्महर्षिः अर्घ्यादिसम्पूजितासनस्थो व्यासेन पृष्टप्रहसन्निवाह किं चिन्तया कृष्णभजस्व देवीं कृपावती वाञ्छितदानदक्षाम् अहेतुरेषा खलु सर्वहेतुर्निरस्तसाम्यातिशया निरीहा सैषा महाशक्तिरिति प्रसिद्धा यदाज्ञया ब्रह्मरमेशरुद्राः ब्रह्माण्डसर्गस्थितिसंहृतिश्च कुर्वन्ति काले न च ते स्वतन्त्राः यस्याश्च ते शक्तिभिरेव सर्वकर्माणि कुर्वन्ति सुरासुराद्याः मर्त्या मृगा कृष्णपदत्रिणश्च शक्तेर्विधेया क इहा विधेयः प्रत्यक्षमुख्यैर्न च सा प्रमाणैर्ज्ञेया तपोभिः कठिनैर्व्रतैश्च न वेदशास्त्राध्ययनेन चापि भक्त्यैव जानाति पुमान् महेशीं तामेव भक्त्या सततं भजस्व सर्वार्थदां कृष्ण तवास्तु भद्रम् इत्यूचुषी ब्रह्मसुते गते स व्यासस्तपोर्थं गिरिमारुरोह इहास्मि पर्याकुलचित्तवृत्तिर् गुरुं न पश्यामि महत्तमं च सन्मार्गतो मां नय विश्वमातः प्रसीद मे त्वां शरणं व्रजामि सर्वत्र देवी नाम संकीर्तनं श्री महादेव्यै नमः।